कृष्णं वन्दे जगद्गुरुम्। अक्रूरमासाद्य यदा मुकुन्द चापोत्सवार्थं मथुरां प्रविष्टः तदा स पौरैर्जयसी च भाषी गोविन्द दामोदर माधवेति। कंसस्य दूतेन यदैव नीतौ वृन्दावनान्ताद्वसुदेवसूनो रुरोध गोपीभवनस्य मध्ये गोविन्द दामोदर माधवेति। सरोवरे कालियनागबद्धम् शिशुं यशोदातनयं निशम्य चक्रुर्लुटञ्च पदिगोपबाला गोविन्द दामोदर माधवेति। अक्रूरयाने यदुवंशनाथं सङ्गच्छमानं मथुरां निरीक्ष्य ऊचूर्वियोगात् किल गोपबाला गोविन्द दामोदर माधवेति। चक्रन्द गोपी नलिनीवनान्ते कृष्णेन हीना कुसुमे शयाना प्रफुल्लनीलोत्पललोचनाभ्यां गोविन्द दामोदर माधवेति। माता पितृभ्यां परिवार्यमाणा गेहं प्रविष्टा विललापगोपी आगच्छ मां पालय विश्वनाथ गोविन्द दामोदर माधवेति। वृन्दावनस्थं हरिमासु बुद्ध्वा गोपी गता कापि वनं निशायां तत्राप्यदृष्ट्वातिभयादवोचत् गोविन्द दामोदर माधवेति। सुखं शयाना निलये निजेऽपि नामानि विष्णोः प्रवदन्ति मत्स्याः ते निश्चितं तन्मयतां व्रजन्ति गोविन्द दामोदर माधवेति। सा नीरजाक्षीमवलोक्य राधां रुरोद गोविन्द वियोगखिन्नां सखी प्रफुल्लोत्पललोचनाभ्यां गोविन्द दामोदर माधवेति। जिह्वे रसज्ञे मधुरप्रियात्वं सत्यं हितं त्वां परमं वदामि आपन्नयेथा मधुराक्षराणि गोविन्द दामोदर माधवेति। आत्यन्तिकव्याधिहरं जनानां चिकित्सकं वेदविदो वदन्ति संसारतापत्रयनाशबीजं गोविन्द दामोदर माधवेति। ताताज्ञया गच्छति रामचन्द्रे सलक्ष्मणेरण्यचये ससीते चक्रन्द रामस्य निजा जनित्री गोविन्द दामोदर माधवेति। एकाकिनी दण्डककाननान्तात् सानीयमाना दशकन्धरेण सीता तदाक्रन्दननन्यनाथ
గోవింద దామోదర మాధవేతి. రామాద్వియుక్తా జనకాత్మజా సా విచింతయంతి హృది రామరూపం. రురోద సీతా రఘునాథ పాహి. గోవింద దామోదర మాధవేతి. ప్రసీద విష్ణో రఘువంశనాథ. సురాసురాణాం సుఖదుఃఖహేతో. రురోద సీతా తు సముద్రమధ్యే. గోవింద దామోదర మాధవేతి. కృష్ణం వందే జగద్గురు.